नमस्तेभ्यः ॐ नमस्तेभ्यः नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो योगे सवसागुणं नमो हरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो योगे सवसागुणं नमो हरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं नमो सिद्धानं नमो आयुर्यानं नमो वज्रायानं नमो लोये संवत्सराणं नमो अरिहन्तानं
सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सवसाहुनं नमो अरिहन्तानं नमो सिद्धानं
नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आर्यानं नमो वज्रायानं नमो लोहे सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं
नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो उच्चायानं नमो लोये सवसाहुनं नमो अर्यन्तानं
नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं नमो अर्यन्तानं नमो सिद्धानं नमो आयर्यानं नमो भुवच्छायानं नमो लोये सवसाहुनं। जय बोलो पंच परमेष्ठी भगवान की।